දේව කතා. එක්තරා කාලෙකදී ශිව දෙවියන්ගේ භාර්යාව වුණ පාර්වතී මෑණියන් සිය දුර්ගා ස්වරූපයෙන් මහිෂාසුර කියන බිහිසුණු අසුරයා සමග කළ සටනින් ඔහුව පරාජය කරලා ලෝක සත්වයා ඔහුගේ කුරිරුකම් වලින් ගලවා ගන්නවා. පසුව යුද්ධය නිසා කෝපයට වගේම වෙහෙසටත් පත් වෙලා හිටපු දුර්ගා මෑණියන් තමන්ගේ සිත සංසුන් කරගෙන පාර්වතී ස්වරූපයෙන් නැවතත් ශිව දෙවියන් වෙත යන්න කලින් අසල තිබුණු වනාන්තරයට ගිහින් භාවනායෝගීව ඉන්න තීරණය කරනවා. ඉතින් මේ වෙලාවේ වනාන්තරයට ගිය දුර්ගා මෑණියන් මහිෂාසුර සමග යුද්ධ කරපු ස්වරූපය අතහැරලා බොහොම සෞම්‍ය ස්වරූපයකට පරිවර්තනය වෙනවා. පසුව ශිව දෙවියන් උදෙසා භාවනායෝගීව හිටපු දුර්ගා මෑණියන් කෙටි කලකින් නැවත පාර්වතී ස්වරූපයෙන් කෛලාස කූටයේ වෙසෙන ශිව දෙවියන් වෙත යනවා. ඉතින් දුර්ගා මෑණියන් විසින් වනය තුලදී ගත් මෙම ස්වරූපය එතැන් සිට වනදුර්ගා ලෙසින් ප්‍රකට වුණ අතර මිල මුදල් සම්බන්ධ ගැටලු විසඳා ගන්න වනදුර්ගා මෑණියන්ගෙන් විශේෂ ආශිර්වාදය ලබා ගන්න කියලා සඳහන් වෙනවා. ඉතින් අද ගේන මේ මන්ත්‍රය ශ්‍රවණය කරලා වනදුර්ගා මෑණියන්ගෙන් ඔයාගේ මුදල් ගැටලුවට ඉක්මන් උපකාර පතන්න පුළුවන්. මේ මන්ත්‍රය කියනකොටම වනදුර්ගා මෑණියන්ගේ අවධානය ඔයාට ලැබෙන නිසාම මේ මන්ත්‍රයෙන් ප්‍රතිඵල ලබා ගන්න නම් මහලොකු කාලයක් ගත වෙන්නේ නැහැ. ඇතැම් විට පැය 24කටත් වඩා අඩු කාලයකින් ඔයාට අවශ්‍ය මුදල මොනම ක්‍රමයකට හරි ලැබේවි. හැබැයි ඔයාට ඉක්මන් ප්‍රතිඵල ලැබුණා කියලා මන්ත්‍රය අහන එක නතර කරන්නේ නැතිව දින 21ක් සැබෑම භක්තියෙන් සහ විශ්වාසයෙන් අඛණ්ඩව ශ්‍රවණය කරන්න. ඉතින් මේ වීඩියෝ එකේ මේ අතිශය බලගතු වනදුර්ගා මන්ත්‍රය 108 වතාවක් වාදනය වෙනවා. සෑම දිනකම ඔයාගේ හිත සංසුන්ව තියාගෙන ඔයාට පහසු වෙලාවක සම්පූර්ණ වීඩියෝම වරක් විශ්වාසයෙන් ශ්‍රවණය කරලා බලන්න. ඇස්පනා පිටම ප්‍රතිඵල ලැබෙන ආකාරය ඔයාටම දැක ගන්න පුළුවන් වේවි. ඉතින් මේ වගේ වටිනා වීඩියෝ ඔයාලට ගේන දේවකතා YouTube නාලිකාව සබ්ස්ක්‍රයිබ් කරලම මන්ත්‍රයට සමන් දීම ආරම්භ කරන්න. උතුම් වනදුර්ගා මෑණියන්ගේ ආශිර්වාදයෙන් ඔබගේ සියලු මිල මුදල් ගැටලු විසඳේවායි අපි හදවතින්ම ප්‍රාර්ථනා කරනවා. ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः। ॐ ह्रीं दुं उत्तिष्ठ पुरुषिकिं स्वपक्षिभयं मे समुपस्थितं यदि शक्यमशक्यं हुं दुं दुर्गे भगवती शमे स्वाहा नमः। वनदुर्गमूर्तये नमः।